चक्षते योगश्यपतमारधर्मधा आवो जनयथान् दृश्यान्ति सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः वन्यपवतोदर्शने नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः जातविशिष्यपदमा शिवं बभूवते धनो शिवाशरब्जाजातपतजानो रुद्रमृगग्रीवाय सहस्राक्षाय मेघजे अथो ये अस्य तस्मानाहं देभ्यो करन्नमः प्रमञ्च धन्वनस्त्वमभजां यास्तते हस्तपुष्टानां पतये नमो नमो भवश्च हेत्यै जगतां पतये नमो नमो रुद्राय ददाविने क्षेत्राणां स्थानेभ्यस्तवो नमो नमस्तिष्ठद्भ्यो धावद्भ्यस्तवो नमो नमः सभाभ्यस्तभावदिभ्यस्तवो नमो नमो अश्वेभ्योऽश्वपतिभ्यस्तवो नमः स्वेनाभ्यस्तेन निमामृगजभ्यस्वनिभ्यश्च वो नमो नमश्वभ्यस्वपतिभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च पुत्र्याय च नमानुजङ्गिने चेतमले च नमस्ते कृष्णेन वेदाय धने च नमस्वायुधाय च सुधन्वने च नमाय च नमश्चङ्गाय च पशुपतये च नमरुग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयते च नमो घोष्याय च गृह्याय च नमः च विघ्नते च नम आख्यदते च प्रख्यदते च नमो वह्यरिकेभ्यो देवानां हृदयेभ्यः द्रापे अन्धसुष्पते दरिद्रं रुद्रशिवा तनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तमहेमतिं यथा नश्यमसत्रिपदे चतुष्पदे विश्वाजये विदातदस्यामदवरुद्रप्रणेतौ मानामहन्तपदमाना ग्रीष्मयध्वंशरद्धमिः सप्तास्याधम्बरधयः द्रिसप्तधमिधः कृताः देवायज्ञं तन्वानमृतयः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त वेदाहमेदं वरयं महान्तम् आदित्यवर्णौ दैवे स्वस्तिरस्तनः स्वस्तिर्मानजेभ्यः ऊर्ध्वं जगादभेषजं कण्णा अस्तद्विपदे चञ्जदुष्पदे सर्वभूतानां श्रीर्मे भजतु अलक्ष्माभूतिं वाचागोरूपमन्नस्य वैश्रे त्रियदां विदाम्बवकर्तम श्रियम् आवत्सजन्तस्निग्धानि विश्वरायः अन्यो वज्रन्नभिरामावरुद्धः अभिप्रेः दक्षिणं घोषं विजयाय कृण्महे विजय सकृतिस्नाकं मन्यो अधिपाभवेयं वर्णस्तमन्यो धियं दधा आनयन्तां महतो देवालयः